अधिकारी रहा, मंच में विराजमान रहा, विद्वान रहा, अतः समुपस्थित रहा, शिक्षक रहा, अहम प्राथमिक विद्यालय के अध्यापक रहा, अहम सर्वथा प्रथमं भवद्भ्यः सर्वेभ्यः धन्यवादं करामि यत् मह्यं भवद्भिः समयः प्रदत्तः। भारतस्य प्रतिष्ठेत्वे संस्कृतं संस्कृतिस्तथा, भारतस्य वैभवं किं, भारतस्य वैभवं संस्कृतं, भारतं कृते भारतं भाथा ज्ञाने गतः यः देशः सः भारतः। स्वामी विवेकानंद जी तथा भारत वर्षीय आसीत, सः नरेन्द्रः तस्य नाम आसीत, बाल्यकालस्य तस्य मनसि इच्छा आसीत् यत् भारतस्य वैभवं समग्रे विश्वे कथं प्रसरे, समग्रे विश्वे भारतस्य संस्कृति जागरूकते, सनातनी संस्कृति तस्य संस्कृत्या कथं प्रचारः प्रसारः भवेत्। तदर्थं सः विवेकानन्दः शिकागो नगरं प्रति गतवान्। तत्र गत्वा तेन भारतीय संस्कृत्या यत् वैशिष्ट्यमस्ति तस्य भारतीय संस्कृत्या वैशिष्ट्यस्य प्रतिपादनं कृतवान्। का वैशिष्ट्यं, किं वैशिष्ट्यं? वयं भारतीयाः केवलम् अस्माकं सम्बन्धः मानवेन सह नास्ति। पश्यन्तु भारत भूमेः जनाः न, पश्यन्तु विश्वजनाः, अस्माकं भारतौ भारतीय संस्कृतौ अस्माकं सम्बन्धः मानवेतर अपि अस्ति। चंदा मामा भारतदेशे चंदा मामा कथ्यते, विदेशेषु चंद्रः कदाचित् उपग्रहस्य सैटेलाइट, परन्तु भारतवर्षे वयं चंदा मातु मामा इति कथयामः। चंदा मामा गौ गंगा अस्माकं माता भवति, सः विदेशे गत्वा आरम्भे एव उक्तवान् आदरणीयः भ्रातरः भगिनश्च। अतः अहं चिन्तयामि यत् संस्कृतभाषायाः कृते विवेकानन्देन विश्वे किम् उक्तम् इति अत्र चर्चा अपेक्षिता वर्तते। यदि भारतीयसंस्कृतेः विषये, भारतीयसंस्कृत्याः गौरवं वा विषये किञ्चित् ज्ञानम् आवश्यकं चेत् संस्कृतस्य ज्ञानम् आवश्यकं। संस्कृतभाषायाः अस्माकं वेदाः, पुराणानि, उपनिषदाः, शास्त्राणि सर्वाणि सन्ति। अतः सर्वाणि शास्त्राणि ज्ञातुं संस्कृतभाषायाः ज्ञानम् आवश्यकं। तदर्थं न केवलं भारते अपि तु विश्वे जनाः संस्कृतस्य अध्ययनं कुर्युः। संस्कृतभाषा आसीत् पूर्वं, शङ्कराचार्यस्य शुकः अपि संस्कृतेन वदन्ति स्म, परन्तु इदानीं यदा विदेशीयजनाः आगताः, पाश्चात्यजनाः आगताः, तदा संस्कृतस्य ह्रासः जातः। अतः संस्कृतभाषायाः पुनरुत्थानाय विवेकानन्दः निवेदितवान् अस्मादपि वैदेशिकजनानि यत् इयं भाषा कठिना नास्ति, इयं भाषा एकवर्गीया भाषा नास्ति, केवलं ब्राह्मणानां भाषा, विवेकानन्दः उक्तवान् तथा नास्ति। किं कालिदासः ब्राह्मणः आसीत्, वाल्मीकिः ब्राह्मणः आसीत्, तथा नास्ति। विश्वे अयि विश्वजनाः वसुधैव कुटुम्बकं, भवन्तः सर्वे अपि संस्कृतस्य अध्ययनं कुर्युः। यावत्कालपर्यन्तं संस्कृतस्य अध्ययनं न भविष्यति तावत्कालपर्यन्तं भारतीयसंस्कृत्याः ज्ञानं भवितुं न शक्यते। अतः वस्तुतः समयस्य न्यूनता अस्ति, अहं लघु अध्यापकः, अतः विवेकानन्दं स्मरामि यत् तेन उक्तं भारतीयसंस्कृति विश्वे सर्वश्रेष्ठा संस्कृति वर्तते, भारत जगद्गुरु अस्ति। अतः यावत्कालपर्यन्तं संस्कृतभाषायाः विश्वस्तरे प्रचारः प्रसारः न भविष्यति तावत्कालपर्यन्तं पुनरपि जगद्गुरुपदं वयं न प्राप्स्यामः। जयतु संस्कृतं।